भूत प्रेत पिशाचाद्या यस्य स्मरण मात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामितं यन्नाम स्मरणाद दैन्यं पापं तापश्च नश्यति भीतिग्रहरति दुःस्वप्नं दत्तात्रेयं नमामितं ददृस्फोटक कुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामितं संगजादेश कालोत्था अपि सांक्रमिका गदः शाम्यन्ति यत्स्मरणतो दत्तात्रेयं नमामितं सर्परुश्चिकदष्टानां विशारतानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामितं त्रिविदोत्पातशमनं विविधारिष्टनाशनं यन्नाम क्रूरभीतिघ्नं दत्तात्रेयं नमामितं वैर्यादिकृतमन्त्रादि प्रयोगायस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामितं यच्छिष्य स्मरणात् सद्यो गतनष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामितं जयलाभयशः काम दातुर्दत्तस्य यस्तवम् भोगमोक्ष प्रदस्ये मम पठेत् दत्त प्रियो भवेत् पठेत् दत्त प्रियो भवेत् पठेत् दत्त प्रियो भवेत् इति श्री वासुदेवानंद सरस्वती विरचित दत्तस्तव स्तोत्रम् संपूर्णम्।